त्र्यम्बके गौरी नारायणी नमोऽस्तु ते सृष्टे स्थिति विनाशन शक्ति भूत सनातनी गुणाश्रय गुणमय नारायणी नमो शरणागत दीनरत परित्राण परायण सर्वस्य आरती हरे नमोऽस्तु ते जय नारायणी नमोऽस्तु ते जय नारायणी नमोऽस्तु ते जय जय श्री गुरु महाराज जी की जय जय महामयी की जय स्वामी जी महाराज जी की जय जय राज महाराज जी की जय Page number 20. Ya Devi Sarva Bhuteshu. या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण
संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः
Page number 6, Prakritim Paramam. Tadbhavaranjitakaram
pranamami muhur muhu pavitram charitam yasya pavitram jivanam tatha pavitrata swarupinyai tasyai kurmo namo namaha devim prapannam pranatartihan Saradam Bhakti Vijnana Datrim Daya Swarupam Pranamami Nityam Snehena Bhatnasi Manos Madiyam Doshana Shesham Saguri Karoshi Ahe Tunano Daya Se Sadoshan Svanke Grahitva Yaditam Vichitram Prasida Matar Vinayena Yache Nityam Bhavasneha Vati Suteshu Premaika Bindum Chiradakta Chitte Vishin Chachitam Kuruna Sushantam Jananim Saradam Devim Ramakrishnam Jagad Guru Padapadme Tayo Shritva Pranamami Muhur Page 148. De goma de cadet. Thank you.
Sarade Shubhade